Hare Krishna, everyone. We are recording the important verses from Srimad Bhagavatam, and today we will record from 7th canto, 9th chapter, 10th shloka onwards. Okay, so all of you please listen. Shloka number 7.9.10. विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्दमुखो विमुखात् स्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः. 7.9.19. बालस्य नेह शरणं पितरौ नरसिंह नार्तस्य चागदम् उदन्वति मज्जतो नौः तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्टः तावद्विभो तनुभृतां त्वत् उपेक्षितानाम्. 7.9.38. इत्थं नितीर्य ऋषिदेव झषावतारैः लोकान् विभावयसि हंसि जगत्प्रतीपान् धर्मं महापुरुषपासि युगानुवृत्तम् छन्नः कलौ यत् अभवस्त्रियुगत युगता युगोथ युगोतः सत्वम्. 7.9.43. नैवोद्विजे परदुरत्यया वैतरण्याः त्वद्वीर्यगायन महामृतमग्नचित्तः शोचे ततो विमुखचेतस इन्द्रियार्थ माया सुखाय भरम् उद्वहतो विमूढान्. 7.9.44. प्रायेण देवमुनयः स्वमुक्तिकामाः मौनं चरन्ति विजने न परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुक्ष एकः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये. 7.9.45. यन्मैथुनादिग्रहमेदि सुखं हि तुच्छम् कण्डूयनेन करयोरिव दुःखम् तृप्यन्ति नेह कृपणा बहुदुःखभाजः कण्डूतिवन् मनसिजं विषहेत धीरः. 7.11.35. यस्य यल्लक्षणं प्रोक्तं पुंसो वर्णाभिव्यञ्जकम् यद् अन्यत्रापि दृश्येत तत्तेनैव विनिर्दिशेत्. 7.12.1. श्रीनारद उवाच ब्रह्मचारी गुरुकुले
वसन्दान्तो गुरोर्हितम् आचरन् दाशवन् नीचः गुरौ सुदृढसौहृदः 7.12.9 न्वान्वग्निप्रमाद नामाः घृतकुम्भ समपुमान् सुताम् अपि रहो जह्याद् अन्यदा यावदर्थकृत् हरे कृष्णा कृष्ण कृष्णा हरे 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 रामा राम राम हरे